राज्यसभायाम् अद्य भवेत् आपराधिक विधिसम्बद्धेषु त्रिषु विधेयकेषु चर्चा। गृहमन्त्री अमितशाहः सदने उत्तरेत्। मुख्यनिर्वाचनायुक्तस्य अन्येषां निर्वाचनायुक्तानां नियुक्तिसम्बद्धं विधेयकम् अद्य लोकसभायाम् अभ्युपगतं भवेत्। लोकसभायां पारितं गते नूतनापराधिकविधौ प्रथमवारं कृता आतङ्कवादस्य व्याख्या। मॉब लिंचिंग प्रभृतिभ्यः जघन्यापराधेभ्यः भविष्यति मृत्युदण्डः। गृहमन्त्री अमितशाहः उक्तवान् यत् नूतनविधेः उद्देश्यं केवलं दण्डनं न अपितु तेन सह न्यायसुनिश्चितिः अस्ति। उपराष्ट्रपतेः जगदीप धनखडवर्यस्य अपमानानन्तरं संसदः आरभ्य मार्गानि यावत् प्रदर्शनानि। विपक्षव्यवहारस्य आलोचना। भाजपा किसान मोर्चा इत्यनेन अपि कृतं प्रदर्शनम्। ज्ञानवापी प्रकरणे अद्यतनं दिनं महत्वपूर्णं। सार्धैकसहस्राधिकपत्रयुते भारतीय पुरातात्विक सर्वेक्षणस्य वृत्ते वाराणसी न्यायालयः अद्य निर्णयं श्रावयेत्। हमास मिश्रयोः मिथः परिणामं विना समाप्ता वार्ता। इस्राएल सेनया हमास नेतृत्वयुतस्य सुरङ्गमार्गस्य कृतः उल्लेखः। गाजा इत्यत्र मानवीय सहायताम् आलक्ष्य संयुक्तराष्ट्रे प्रवर्तमानमतदाने अपि अस्ति विलम्बः। भारत दक्षिणाफ्रीका दलयोः मिथः स्पर्धात्रयस्य एकदिवसीयायाः क्रिकेट क्रीडा शृङ्खलायाः अन्तिमः क्रीडाद्वन्द्वः अद्य। तत्रैव भारतीय महिला क्रिकेट दलम् अद्य प्रभृति ऑस्ट्रेलिया दलेन सह निकषस्पर्धामात्रं क्रीडेत्। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। संसदः शीतकालिकसत्रस्य अन्तिमसप्ताहः प्रवर्तमानः अस्ति। तावत् लोकसभायाम् अद्य ऐषमः मुख्यनिर्वाचनायुक्तविधेयकम् अन्यनिर्वाचनायुक्तविधेयकद्वयं चर्चार्थम् अभ्युपगमनार्थं च सूचीबद्धम् अस्ति। एतदतिरिच्य सूचनाप्रसारणमन्त्री अनुरागसिंहठाकुरः प्रेस् आवधिकपञ्जीकरणविधेयकं चर्चार्थं प्रस्तुयात्। एतस्य विधेयकस्य माध्यमेन समाचारपत्राणां, पत्रिकाणां, पुस्तकानां च पञ्जीकरणप्रक्रिया सरला भविष्यति। तावत् राज्यसभया उक्तं विधेयकद्वयं प्रागेव अभिस्वीकृतं। तत्रैव गृहमन्त्री अमितशाहः राज्यसभायां भारतीयन्यायसंहिता, भारतीयनागरिकसुरक्षासंहिता, भारतीयसाक्ष्यविधेयकानि चर्चार्थम् अभ्युपगमनार्थं च प्रस्तुयात्। तावत् सञ्चारमन्त्री अश्विनी वैष्णवः ऐषमः दूरसञ्चारविधेयकं चर्चार्थम् उपस्थापयिष्यति। अवधेयं यत् उक्तं विधेयकचतुष्टयं लोकसभया बुधवासरे एव अभिस्वीकृतम्। प्रधानमन्त्री नरेन्द्र मोदी कुवैत देशस्य अमीर इति रूपेण दायित्वं स्वीकृतवते नूतनशासकाय शेख मिशाल अल अहमद अल जबर अल सबा इत्यस्मै शुभकामनाः वर्धापनानि च संसूचितवान्। प्रधानमन्त्री एक्स इत्यत्र लिखितवान् यत् कुवैत इत्यत्र अमीररूपेण दायित्वग्रहणाय महामहिम्ने शेख मिशाल अल अहमद अल जबर अल सबा इत्यस्मै शुभकामनाः वर्धापनानि च। विश्वसिमि यत् आगामि वर्षेषु अस्माकं सम्बन्धाः इतोपि दृढाः भवेयुः, अथ च कुवैत देशः भारतीयं समुदायं सततं प्रोत्साहयेत् इति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः तेलङ्गानाराज्यस्य यात्रायाम् अस्ति। तत्र सा अद्य राष्ट्रपतिनिलयम् इत्यत्र विभिन्नानां परियोजनानाम् उद्घाटनं कुर्यात्। तत्रैव गतसायं राष्ट्रपतिवर्या तेलङ्गानाराज्यस्य सिकन्दराबादे MNR इत्येतस्य शैक्षणिकसंस्थानस्य स्वर्णजयन्तीसमारोहे सम्मिलिता अभवत्। समारोहं सम्बोधयन्ती राष्ट्रपतिवर्या उक्तवती यत् शिक्षा स्वास्थ्यगतक्षेत्रविकासः देशस्य विकसितराष्ट्रनिर्माणे महत्वपूर्णां भूमिकां निभालयिष्यति। सा कथितवती यत् महिलानाम् आवश्यकताः स्वास्थ्यशिक्षाक्षेत्रे वञ्चितानां प्राथमिकताः च अवश्यम् अवधातव्याः। अत्रान्तरे राष्ट्रपतिना ग्रामवासिभ्यः स्वास्थ्यशिक्षाप्रदाने विशेषतया बलं प्रदत्तम्।
राष्ट्रपतिना उक्तं यत् तेलङ्गानायाः समृद्धसंस्कृतिपरम्पराः जगति प्रसिद्धाः सन्ति। ध्येयं यत् राष्ट्रपतिः श्वः अर्थात् शुक्रवासरे राष्ट्रपतिनिलयम् इत्यत्र भवने राज्यस्य गणमान्येभ्यः प्रमुखनागरिकेभ्यः शिक्षाविद्भ्यः च आयोक्ष्यमाणे विशेषसमारोहे अध्यक्षतां समाचरिष्यति। तत्रैव डिसेम्बर् मासस्य 23 दिनाङ्के राष्ट्रपतिः राजस्थानराज्यस्य पोखरणस्थले लाइव फायरिंग इत्येतम् अभ्यासं नयनगोचरीकरिष्यति इति। शिक्षा और स्वास्थ्य से जुड़े कार्यक्रम को मैं विशेष महत्व देती। शिक्षा के माध्यम से ही जीवन में आगे बढ़ने के द्वार खुलते हैं। अच्छे स्वास्थ्य के बल पर ही कोई भी व्यक्ति सक्रिय रह सकता है। आपके इस संस्थान ने शिक्षा और स्वास्थ्य के क्षेत्र में योगदान दिया है। इसके लिए मैं संस्थापकों, प्रबंधन के सदस्यों तथा सभी विद्यार्थियों और लाभार्थियों को बहुत बहुत बधाई देती हूँ। दिल्ली मदिरा नीति प्रकरणम् अवलम्ब्य प्रवर्तमाने अन्वीक्षणक्रमे प्रवर्तननिदेशालयेन महत्वपूर्णानां प्रश्नानाम् उत्तरं प्राप्तुं दिल्ल्याः मुख्यमन्त्री अरविन्द केजरीवालः परिपृच्छार्थं समाहूतः अस्ति। एषा परिपृच्छा अद्य दिल्लीस्थिते प्रवर्तननिदेशालयस्य मुख्यालये निश्चिता आसीत्। परम् अरविन्द केजरीवालः अत्र नैव उपस्थितः स्यात्। सूच्यते यत् ध्यानसाधनार्थम् अरविन्द केजरीवालः दिल्लीतः बहिः अस्ति। अतः अद्य परिपृच्छायां नैव सः उपस्थास्यति। यद्यपि नैव एतत् प्रथमं यदा अरविन्द केजरीवालः प्रवर्तननिदेशालयसमक्षं परिपृच्छार्थं नैव उपस्थितः भवति। इतः पूर्वमपि निर्वाचनप्रचारव्याजेन सः प्रवर्तननिदेशालयस्य समक्षं नैव उपस्थितः आसीत्। ज्ञानवापि प्रकरणे अद्य अतीव महत्वपूर्णं दिनमस्ति। सार्धैकसहस्राधिकपत्रसमन्वितं सर्वेक्षणप्रतिवेदनम् अवलम्ब्य वाराणसीस्थः न्यायालयः स्वीयं निर्णयं श्रावयिष्यति। भारतीयपुरातत्त्वसर्वेक्षणेन डिसेम्बर् मासस्य 18 दिनाङ्के प्रतिवेदनं प्रस्तुतमासीत्। अवधेयं यत् एकतः हिन्दुपक्षेण सर्वेक्षणप्रतिवेदनमालक्ष्य त्वरितप्रभावेण प्रतिक्रियायै अनुरोधः कृतः आसीत्, तत्रैव मुस्लिं पक्षेण अत्र आपत्तिः प्रकटिता आसीत्। IPC, CRPC इत्येतानि समेत्य 3 आपराधिकविधिसम्बद्धानि विधेयकानि लोकसभायाम् अभ्युपगतानि। संसदः स्वीकृतेः अनन्तरम् ऐषमः संशोधितं भारतीयन्यायसंहिताविधेयकं, भारतीयनागरिकसुरक्षासंहिताविधेयकम् अथ च भारतीयसाक्ष्यविधेयकम् उपनिवेशकाले निर्मितानां भारतीयदण्डसंहिता प्रभृतिविधेयकानां स्थानं स्वीकुर्युः। केन्द्रीयः गृहमन्त्री अमितशाहः बुधवासरे लोकसभायां विधेयकचर्चावधौ सविस्तरम् उत्तराणि प्रस्तुतवान्। सः तत्रोक्तवान् यत् एतेषां विधीनाम् उद्देश्यं दण्डनं नास्ति, अपि तु न्यायः अस्ति। तत्रैव गृहमन्त्री उक्तवान् यत् नूतनविधौ राजद्रोहः देशद्रोहत्वेन अभिस्वीकृतः। देशस्य अखण्डतानाशकान् कदापि नैव त्यक्ष्यामः। सः एतदपि उक्तवान् यत् प्राक्तनविधयः विदेशीशासकैः केवलं स्वसाम्राज्यस्थापनाय निर्मिताः आसन्, परन्तु नूतनविधिषु मानवतायै, देशवासिनाम् अधिकारेभ्यः स्वतन्त्रतायै च प्राथमिकता कल्पिता अस्ति। सः एतदपि उक्तवान् यत् नूतनविधिः अस्माकं भावनानुकूलः अस्ति। अस्माकं प्रशासनेन कृताः सर्वाः प्रतिज्ञाः वयं पूरयिष्यामः इति। 2 बार इस देश की जनता ने ऐसी सरकार चुनी जिस सरकार ने अपने पूरे मैनिफेस्टो को अक्षरशः लागू करने का काम किया है और जिस मैनिफेस्टो को मैंडेट किया था इसको लेकर फिर से जनता के सामने जाएंगे। हमने कहा था हम धारा 370 और 35 से हटा देंगे, हट गई। हमने वादा किया था आतंकवाद, उग्रवाद और के खिलाफ जीरो टॉलरेंस की नीति सरकार बनाएगी और सुरक्षा कर्मियों को फ्री हैंड देंगे, हमने दिया। हमने मान्यवर कहा था कि अयोध्या में जितना हो सके उतना जल्दी राम मंदिर बनाएंगे और 22 जनवरी को वहां पर राम लल्ला विराजमान होगा। ये नरेंद्र मोदी सरकार है मान्यवर, जो कहती है वो करती है।
लोकसभाध्यक्षः ओम बिरलाः उपराष्ट्रपतिं राज्यसभायाः सभापतिं च जगदीप धनखडवर्यं मिलितवान्। अत्रान्तरे सः संसत्परिसरे सांसदैः उपराष्ट्रपतेः संवैधानिकपदस्य अपमानपरं कृतं गम्भीरदुर्व्यवहारं च आलक्ष्य स्वीयां चिन्तां प्रकटितवान्। अनुचितव्यवहारमालक्ष्य लोकसभायाम् इतोपि सांसदद्वयं निलम्बितं कृतं। शीतसत्रे एतावता 43,अधिकैकशतं सांसदाः निलम्बिताः कृताः। लोकसभायां सांसदः सी थॉमस इत्यसौ AM आरिफ इत्यसौ च फलकप्रदर्शनाय सदनस्य वेल् इति क्षेत्रे प्रवेशाय च संसदः प्रवर्तमानात् शीतकालीनसत्रात् निलम्बितौ कृतौ। उपहासानुकृतिकं विवादम् आलक्ष्य केन्द्रीय सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः स्वीयां प्रतिक्रियां प्रकाशितवान्। सः उक्तवान् यत् सद्यः सम्पन्नेषु निर्वाचनेषु पराजयं प्राप्तं विपक्षिदलं नैराश्यं गतम् अस्ति। सूचना प्रसारण मन्त्रिणा कथितं यत् इण्डीतः संयुते नेतृभिः कृतम् उपराष्ट्रपतेः अपमाननं विपक्षस्य अहङ्कारं प्रदर्शयति। संविधानविरोधि मानसिकतायाः च प्रमाणभूतः अस्ति एषः आचारः। चुनाव की पराजय से हताश और निराश विपक्ष, ये दोनों उनके चेहरे पर नजर आती है। हार से बौखलाहट और हार की बौखलाहट। और ये जो कुकृत्य किया गया है और जिस तरह से उसको पिक्चराइजेशन करके एम्प्लीफाई किया गया, उसका प्रचार प्रसार करने के लिए कोई और नहीं, श्रीमान राहुल गांधी स्वयं लगे थे। ये न केवल उपराष्ट्रपति जी का अपमान किया है, बल्कि एक बड़े समुदाय का अपमान किया, जिनको अवसर मिला। देश में अगर देखा जाए, राष्ट्रपति जी के बाद उपराष्ट्रपति जी का पद आता है, और उसको भी अपमानित करने में कांग्रेस ने और सहयोगी दलों ने कोई कसर नहीं छोड़ी। पहले राष्ट्रपति जी का अपमान किया, तो अनुसूचित जनजाति का जिस तरह से अपमान किया गया, वो देश ने देखा। कांग्रेस के सांसदों ने, कांग्रेस के नेताओं ने राष्ट्रपति जी के अपमान में भी कोई कसर नहीं छोड़ी। अब उपराष्ट्रपति जी का भी अपमान नहीं सहेगा हिंदुस्तान। दरभंगा मंदिरन्यास समिति द्वारा बलिं विरुध्य प्रकाशितः प्रतिषेधनिर्णयः परावर्तितः। इतः पूर्वं पटनास्थितात् न्याससमिति पक्षतः आदेशः प्रकाशितः आसीत् यत् दरभंगास्थिते श्यामामायी इति मन्दिरपरिसरे बलिक्रमः नैव आचरिष्यते। समितिद्वारा कृतं निर्णयं विरुध्य तत्र जनसागरे महत् आक्रोशः दृष्टिङ्गतः। तैः मार्गेषु प्रदर्शनानि अपि आचरितानि। अतः पर्यन्तं प्रशासनेन पुनरपि निर्णयः प्रकाशितः। एतदनु आस्थावन्तः जनाः मन्दिरपरिसरे बलिम् अर्पयितुं शक्नुवन्ति, परम् एतदर्थं मन्दिरप्रशासनद्वारा न कथमपि व्यवस्था विधास्यते, न च कथमपि शुल्कं ग्रहीष्यते। प्रकरणे मन्दिरन्याससमितेः पदाधिकारी SN झाः उक्तवान् यत् जनभावनाः निधाय पुनः एष बलिक्रमनिर्णयः गृहीतः अस्ति। भारत दक्षिणाफ्रीकादलयोः मिथः स्पर्धात्रयस्य एकदिवसीयायाः क्रिकेट् क्रीडाशृङ्खलायाः अन्तिमः क्रीडाद्वन्द्वः अद्य भविष्यति। तत्रैव भारतीयमहिला क्रिकेट् दलम् अद्य प्रभृति मुम्बै महानगरे ऑस्ट्रेलिया दलेन सह निकषस्पर्धां क्रीडेत्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्। दुनिया की